ಶ್ರೀ ಗುರುಭ್ಯೋ ನಮಃ ಓಂ ಎಲ್ಲರಿಗೂ ನಮಸ್ಕಾರ ನಾನು ಅಗ್ರೇಸರಹ ಎಸ್ ಭಾರದ್ವಾಜ್ ನಾನು ಇಂದು ದೇವಿ ಸೂಕ್ತವನ್ನು ಪಠಿಸಲಿದ್ದೇನೆ ನಾನು ಕೇಶವಕೃಪ ವೇದ ಯೋಗ ಕಲಾ ಶಿಬಿರದಲ್ಲಿ ಋಗ್ವೇದ ಒಂದನೇ ವರ್ಷದಲ್ಲಿ ವ್ಯಾಸಂಗ ಮಾಡಿದ್ದೇನೆ ಇದೀಗ ನಿಮ್ಮ ಮುಂದೆ ದೇವಿ ಸೂಕ್ತ ॐ अहं रुद्रेभिर्वसोभिः सराम्यहमा नित्ये हृत विष्पदे एवैः अहं मित्रावरुहणो भाविभर्म्यहमिन्द्राग्नि अहमश्मिनोभा अहं सोम माहनसंभर्म्यहम् त्वष्टा आरमुतपूषणं भगम् अहं दा प्रवीण हविष्णाते सुप्रव्ये यजमानाय सुन्वते अहम राष्ट्रे संगमानी वसूनां चिकितुषी प्रथमा यज्ञानां तामा आदेवा व्याधदु पुरुत्रा भूर्या यासो अन्नामत्तियो विपश्याति यः प्राणिः तियं शृणुत्युक्तम् अमन्तो मान्त उपश्रियन्ति श्रुतिश्रुत श्रद्धिवन्ते एव वदामि अहमेव स्वयमिदं वादामि जुष्टम् मानुषेभिः यं कामयेतमुग्रम् कृणोमि तं ब्रह्माणं तमृशन्तं सोमे श्रु अहं रुद्राय धनुराता नोमि ब्रह्मद्विशेष रामे हन्त वा उ अहं धना आय कृणोम्यहम् देव्या पृथिवे आविवेशा अहं सोवे पितरामस्य ऊर्ध्वम् मम यो रप्स्वा अन्तः ततो वितिष्ठं वाता इव प्रभा माणा भुवनानुविश्वा परो दिवा पर एना पृथिव्यै तवाति महिना सम्बभूव ॐ शान्ति शान्तिशान्तिः